ॐ सहस्रारे महाचक्र कर्पूरादवले गुरुः पातु मां बटुको देवो भैरवः सर्वकर्मसु पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा आग्नेयं च रुरुः पातु दक्षिणे चण्डभैरवः नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः भीषणो भैरव पातु उत्तरस्यां तु सर्वदा संहार भैरवपादीशान्या च महेश्वरः ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः रामदेवो वनान्ते च वने घोरस्ततावतु जले तत्पुरुषः पातु स्थले ईशान एव च डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभु हाकिनी पुत्रकः पातु दारास्तु लाकिनी सुतः पातु शाकिनिकः पुत्रः सैन्यं वै कालभैरवः मालिनी पुत्रकः पातु पशूनश्वान् गजस्तथा महाकालोऽवतु क्षेत्रं श्रियं मे सर्वतो गिरा वाद्यं वाद्यप्रिय पातु भैरवो नित्यसम्पदा इति श्रीभैरवकवचं सम्पूर्णम्।